ओम श्री राधा कृष्णाभ्याम नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महात्म्ये अध्याय 2 अथ द्वितीयो अध्यायः। नारद उवाच वृथा खेदयसे बाले अहो चिन्तातुरा कथं श्रीकृष्णचरणाम्भोजं स्मर दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकश्मलात् पालिता गोपसुन्दर्यः सकृष्णः क्वापि नो गतः। त्वं तु भक्तिः प्रिया तस्य सततं प्राणतोऽधिका। त्वयाहूतस्तु भगवान् याति नीचग्रहेष्वपि। सत्यादित्रियुगे बोध वैराग्यो मुक्तिसाधकौ कलौ तु केवला भक्तिर्ब्रह्म सायुज्यकारिणी। इति निश्चित्य चिद्रूपः सद्रूपा त्वां ससर्जः। परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां। बद्ध्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा। त्वां तदाज्ञापयत् कृष्णो मद्भक्तान् पोषयेति च। अङ्गीकृतं त्वया तद्वै प्रसन्नो भूद्धरिस्तदा। मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ। पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च। भूमौ भक्तविपोषाय छायारूपं त्वया कृतं। मुक्तिं ज्ञानं विरक्तिं च सहकृत्वा गता भुवि। कृतादिद्वापरस्यान्तं महानन्देन संस्थिता। कलौ मुक्तिः क्षयं प्राप्ता पाखण्डामय पीडिता। त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा। स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च। पुत्रीकृत्य त्वयेमौ च पार्श्वे स्वस्यैव रक्षितौ। उपेक्षातः कलौ मन्दौ वृद्धौ जातौ सुतौ तव। तथापि चिन्तां मुञ्च त्वमुपायं चिन्तयाम्यहं। कलिना सदृशः कोऽपि युगो नास्ति वरानने। तस्मिंस्त्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यधर्मान् तिरस्कृत्य पुरस्कृत्य महोत्सवान्। तदा नाहं हरेर्दासो लोके त्वां न प्रवर्तये। त्वदन्विताश्च ये जीवा भविष्यन्ति कलाविह। पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं। येषां चित्ते वसेद्भक्तिः सर्वदा प्रेमरूपिणी। न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वा शूरोऽपि वा। भक्तियुक्तमनस्कानां स्पर्शनेन प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा। हरिर्हि साध्यते भक्त्या प्रमाणं तत्र गोपिकाः। नृणां जन्मसहस्रेण भक्तौ प्रीतिर्हि जायते। कलौ भक्तिः कलौ भक्तिर्भक्त्या कृष्णः पुरः स्थितः। भक्तिद्रोहकरा ये च ते सीदन्ति जगत्
कल्पत्रये दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्दकः अलं व्रतैरलं तीर्थैरलं योगैरलं मखैः अलं ज्ञानकथालापैर्भक्तिरेकैव मुक्तिदा। सूत उवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य च सा सर्वाङ् पुष्टिसंयुक्ता नारदं वाक्यमब्रवीत्। भक्तिरुवाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचिद् विमुञ्चामि चित्ते स्थास्यामि सर्वदा कृपालुना त्वया साधो मद्बाधाध्वंसिता क्षणात् पुत्रयोश्चेतना नास्ति ततो बोधय बोधय। श्रुतोवाच तस्या वचः समाकर्ण्य कारुण्यं नारदो गतः तयोर्बोधनमारेभे कराग्रेण विमर्दयन् मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन् ज्ञानप्रबुध्यतां शीघ्रं रे वैराग्यप्रबुध्यतां वेदान्तघोषैश्च गीतापाठैर्मुहुर्मुहुः बोध्यमानौ तदा तेन कथञ्चिच्चोत्थितौ बलात् नेत्रैरनवलोकन्तौ जृम्भन्तौ सालसाबुभौ बकवत्पलितौ प्रायः शुष्ककाष्ठसमाङ्गकौ क्षुत्क्षामौ तौ निरीक्ष्यैव पुनः स्वापपरायणौ ऋषिश्चिन्तापरो जातः किं विधेयं मयेति च अहो निद्रा कथं याति वृद्धत्वं च महत्तरं चिन्तयन्निति गोविन्दं स्मारयामास भार्गव व्योमवाणी तदैवा भून्मारिषे खेद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः एतदर्थं तु सत्कर्मं सुरर्षे त्वं समाचर तत्ते कर्माभिधास्यन्ते साधवः साधुभूषणाः सत्कर्मणि कृते तस्मिन् सन्निद्रावृद्धतानयोः गमिष्यति क्षणाद् भक्तिः सर्वतः प्रसरेष्यति इत्याकाशवचः स्पष्टं तत्सर्वैरपि विश्रुतं नारदो विस्मयं लेभे नेदं ज्ञातमिति ब्रुवन्। नारद उवाच अनयाकाशवाण्यपि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत् तयोः क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं तदुक्तं व्योमभाषया। सूत उवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं तीर्थं विनिष्क्रम्य प्रच्छन्मार्गे मुनीश्वरान् वृत्तान्तः श्रूयते सर्वैः किंचिन्निश्चित्य नोच्यते असाध्यं केचन प्रोचुर्दुर्गेयमिति चापरे मूकीभूतास्तथान्ये तु कियन्तस्तु पलायिताः हाहाकारो महानासीत् त्रैलोक्ये विस्मयावहः
वेदवेदान्तघोषैश्च गीतापाठैर्विबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठत्रिकं यदा उपायो नापरोऽस्तीति कर्णे कर्णे जपन् जनाः योगिनां नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुम् इतरैः मानुषैः एवं ऋषिगणैः पृष्टैर्निर्णयोक्तं दुराशदं ततश्चिन्तातुरः सोऽथ बदरीवनमागतः तपश्चरामि चात्रेति तदर्थं कृतनिश्चयः तावद्ददर्श पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासान् उवाच मुनिसत्तमः। नारद उवाच इदानीं भूरिभाग्येन भवद्भिः सङ्गमोऽभवत् कुमारा ब्रुवतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चहायन् संयुक्ताः पूर्वेषामपि पूर्वजाः सदा वैकुण्ठनिलया हरिकीर्तन तत्पराः लीलामृतरसोन्मत्ताः कथामात्रैकजीविनः हरिः शरणमेव हि नित्यं येषां मुखे वचः अतः कालसमादेष्टा जरायुष्मान्न बाधते येषां भ्रूभङ्गमात्रेण द्वारपालौ हरेः पुरा भूमौ निपतितौ सद्यो यत्कृपातः पुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरैः अशरीरगिरोक्तं यत्किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरं भक्तिज्ञानविरागाणां सुखमुत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः। कुमारा ऊचुः मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि अहो नारद धन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानाम् अग्रणीर्योगभास्करः त्वयि चित्रं न मन्तव्यं भक्त्यर्थम् अनुवर्तिनि घटते कृष्णदासस्य भक्तेः संस्थापना सदा ऋषिर्भिः बहवो लोके पन्थानः प्रकटीकृताः श्रमसाध्यश्च ते सर्वे प्रायः स्वर्गफलप्रदाः वैकुण्ठसाधकाः पन्थाः स तु गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्म तौ निर्दिष्टं व्योमवाचा तु यत्पुरा तदुच्यते शृणुष्वाद्य स्थिरचित्तः प्रसन्निधिः द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च ते तु कर्मविसूचकाः कर्मसूचको नूनं ज्ञानयज्ञः स्मृतो बुधैः श्रीमद्भागवत
आलापः स तु गीतः सुखादिभिः भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् व्रजिष्यति द्वयोः कष्टं सुखं भक्तिर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवत तद्ध्वनेः कलेर्दोषा इमे सर्वे सिंहशब्दाद्ब्रका इव ज्ञानवैराग्यसंयुक्ता भक्तिः प्रेमरसावहा प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति। नारद उवाच वेदवेदान्तघोषैश्च गीतापाठैः प्रबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठत्रिकं यदा श्रीमद्भागवत आलापत् तत्कथं बोधमेष्यति तत्कथासु तु वेदार्थः श्लोके श्लोके पदे पदे छिन्दन्तु संशयं हीनं भवन्तो मोघदर्शनाः विलम्बो नात्र कर्तव्यः शरणागतवत्सलः। कुमारा ऊचुः वेदोपनिषदां सारात् जाता भागवती कथा अत्युत्तमा ततो भाति पृथग्भूता फलाकृतिः आमूलाग्रं रसतिष्ठन् नास्ते न स्वाद्यते यथा स भूयः सम्पृथग्भूतः फले विश्वमनोहरः यथा दुग्धे स्थितं सर्पेण स्वादायोपकल्पते पृथग्भूतं हि तद्गव्यं देवानां रसवर्धनम् इक्षूणामपि मध्यान्तं शर्करा व्याप्य तिष्ठति पृथग्भूता च सामिष्टा तथा भागवती कथा। इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितं वेदान्तवेदसुष्णाते गीताया अपि कर्तरि परितापवति व्यासे मुह्यते ज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुःश्लोकसमन्वितं तदीयश्रवणात् सद्यो निर्बाधो बादरायणः तत्र ते विस्मयः केन यतः प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशकम्। नारद उवाच यद्दर्शनं च विनिहन्त्य शुभानि सद्यः यद्दर्शनं च विनिहत्य शुभानि सद्यः श्रेयस्तनोति भवदुःखदवार्दितानां निःशेषशेषमुखगीतकथैकपानाः प्रेम प्रकाशकृतये शरणं गतोऽस्मि। इस श्लोक को फिर से पढ़ देते हैं। यद्दर्शनं च विनिहत्य शुभानि सद्यः श्रेयस्तनोति भवदुःखदवार्दितानां निःशेषशेषमुखगीतकथैकपानाः प्रेम प्रकाशकृतये शरणं गतोऽस्मि। भाग्योदयेन बहुजन्मसमर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृत मोहमदान्धकार नाशं विधाय हि तदोदयते विवेकः। इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये कुमार नारद संवादो नाम द्वितीयो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ तृतीयो अध्यायः।
नारद उवाच ज्ञानयज्ञं करिष्यामि सुखशास्त्रकथोज्ज्वलं भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः कुत्र कार्यो मया यज्ञः स्थलं तद्वाच्यतामिह महिमा सुखशास्त्रस्य वक्तव्यो वेदपारगैः क्रियद्भिर्दिवसैः श्राव्या श्रीमद्भागवती कथा कोविधिस्तत्र कर्तव्यो ममेदं ब्रुवतामितः। कुमारा ऊचुः शृणु नारद वक्ष्यामो विनम्राय विवेकिने गंगाद्वारसमीपे तु तटमानन्दनामकं नानाऋषिगणैर्जुष्टं देवसेद्धनिसेवितं नानातरुलताकीर्णं नवकोमलबालुकं रम्यमेकान्तदेशस्थं हेमपद्मसुसौरभं यत्समीपस्थजीवानां वैरं चेतसि न स्थितं ज्ञानयज्ञस्त्वया तत्र कर्तव्यो ह्यप्रयत्नतः अपूर्वरसरूपा च कथा तत्र भविष्यति पुरस्थं निर्वलं चैव जराजीर्णकलेवरं तद्द्वयं च पुरस्कृत्य भक्तिस्तत्र गमिष्यति तद्द्वयं च पुरस्कृत्य भक्तिस्तत्रागमिष्यति यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजेत् कथाशब्दं समाकर्ण्य तत्रैकं तरुणायते। सूत उवाच एवमुक्त्वा कुमारास्ते नारदेन समं ततः गंगातटं समाजग्मुः कथापानाय सत्वराः यदा यातास्तटं ते तु तदा कोलाहलोऽप्यभूत् भूर्लोके देवलोके च ब्रह्मलोके तथैव च श्रीभागवत पीयूषपानाय रसलम्पटाः धावन्तोऽप्याययुः सर्वे प्रथमं ये च वैष्णवाः भृगुर्वसिष्ठस्य च्यवनश्च गौतमो मेधातिथिर्देवलदेवरातौ रामस्तथा गाधिसुतश्च साकलो मृकण्डुपुत्रात्रिजपिप्पलादाः योगेश्वरौ व्यासपराशरौ च छायाशुको जाजलजह्नुमुख्याः सर्वेऽप्यमी मुनिगणाः सह पौत्रशिष्याः स्वस्त्रीभिरायुरतिप्रणयेन युक्ताः वेदान्तानि च वेदाश्च मन्त्रास्तन्त्राः समूर्तयः दशसप्तपुराणानि षट्शास्त्राणि तथा ययुः गङ्गाद्याः सरितस्तत्र पुष्करादिसरांसि च क्षेत्राणि च दिशः सर्वा दण्डकादिवनानि च नगादयो ययुस्तत्र देवगन्धर्वदानवाः गुरुत्वात् तत्र नायातान् भृगुः सम्बोध्य चानयत् दीक्षिता नारदेनाथ दत्तमासनमुत्तमं कुमारा वन्दिताः सर्वैः निषेदुः कृष्णतत्पराः वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदः स्थितः एकभागे ऋषिगणास्तदन्यत्र दिवौकसः वेदोपनिषदोऽन्यत्र
तीर्थानि यत्र स्त्रियोऽन्यतः। जय शब्दो नमः शब्दः शङ्खशब्दस्तथैव च चूर्णलाजाप्रसूनानां निक्षेपः सुमहान् भूत्। विमानानि समारुह्य कियन्तो देवनायकाः कल्पवृक्षप्रसूनैस्तान् सर्वांस्तत्र समाकिरन्। सूत उवाच एवं तेष्वेकचित्तेषु श्रीमद्भागवतस्य च महात्म्यमुचिरे स्पष्टं नारदाय महात्मने। कुमारा ऊचुः अथ ते वर्ण्यतेष्माभिर्महिमा शुकशास्त्रजः यस्य श्रवणमात्रेण मुक्तिः करतले स्थिता। सदा सेव्या श्रीमद्भागवती कथा यस्याः श्रवणमात्रेण हरिश्चित्तं समाश्रयेत्। ग्रन्थोऽष्टादशसहस्रो 12 स्कन्धसंहितः परीक्षिच्छुकसंवादः शृणु भागवतं च तत्। तावत् संसारचक्रेऽस्मिन् भ्रमते ज्ञानतः पुमान् यावत् कर्णगता नास्ति सुखशास्त्रकथाक्षणम्। किं श्रुतैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहैः एकं भागवतं शास्त्रं मुक्तिदानेन गर्जति। कथा भागवतस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम्। अश्वमेधसहस्राणि वाजपेयशतानि च सुखशास्त्रकथायाश्च कलां नार्हन्ति षोडशीम्। तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधनाः यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः। न गंगा न गया काशी पुष्करं न प्रयागकं सुखशास्त्रकथायाश्च फलेन समतां नयेत्। सुखशास्त्रकथायाश्च फलेन समतां नयेत्। श्लोकार्धं श्लोकपादं वा नित्यं भागवतोद्भवं पठस्व स्वमुखेनैव यदीच्छसि परां गतिं। वेदादिर्वेदमाता च पौरुषं सूक्तमेव च त्रयी भागवतं चैव 12 एव च। 12 प्रयागश्च कालः संवत्सरात्मकः ब्राह्मणाश्चाग्निहोत्रं च सुरभिर्द्वादशी तथा। तुलसी च वसन्तश्च पुरुषोत्तम एव च एतेषां तत्त्वतः प्राज्ञैर्न पृथग् भाव इष्यते। यश्च भागवतं शास्त्रं वाचयेदर्थतोऽस्निशं जन्मकोटिकृतं पापं नश्यते नात्र संशयः। श्लोकार्धं श्लोकपादं वा पठेद् भागवतं च यः नित्यं पुण्यं वाप्नोति। राजसूयाश्वमेधयोः उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैव धेनूनां सेवनं समम्। अन्त्यकाले तु येनैव श्रूयते सुखशास्त्रवाक् प्रीत्या तस्यैव वैकुण्ठं गोविन्दोऽपि प्रयच्छति। हेमसिंहयुतं चैतद् वैष्णवाय ददाति च कृष्णेन सह सायुज्यं सपमान् लभते ध्रुवम्।
आजन्ममात्रमपि येन सठेन किञ्चित् चित्तं विधाय सुखशास्त्रकथा न पीता चाण्डालवच्च खरवद्वत् तेन नीतं मिथ्याश्वजन्म जननी जनिदुःखभाजा जीवच्छवो निगदितः स तु पापकर्मा येन श्रुतं सुखकथा वचनं न किञ्चित् धिक्तं नरं पशुसमं भुवि भाररूपम् एवं वदन्ति दिवि देवसमाजमुख्याः दुर्लभैव कथालोके श्रीमद्भागवतोद्भवा कोटिजन्मसमुत्थेन पुण्येनैव तु लभ्यते तेन योगनिधे धीमन् श्रोतव्या सप्रयत्नतः दिनानां नियमो नास्ति सर्वदा श्रवणं मतं सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मतम् अशक्यत्वात् कलौ बोध्यो विशेषोऽत्र सुखाज्ञया मनोवृत्तिजयश्चैव नियमाचरणं तथा दीक्षां कर्तुं शक्यत्वात् सप्ताहश्रवणं मतं श्रद्धातः श्रवणे नित्यं माघेतावद्धि यत्फलं तत्फलं सुखदेवेन सप्ताहश्रवणे कृतं मनसश्चाजयाद्रोगात् पुंसां चैवायुषः क्षयात् कलेर्दोषबहुत्वाच्च सप्ताहश्रवणं मतं यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं सप्ताहश्रवणे लभेत यज्ञात् गर्जति सप्ताहो गर्जति व्रतात् तपसो गर्जति प्रोच्चैः तीर्थान्नित्यं हि गर्जति योगात् गर्जति सप्ताहो ध्यानात् ज्ञानाच्च गर्जति किं ब्रूमो गर्जनं तस्य रे गर्जति शौनक उवाच साश्चर्यमेतत् कथितं कथानकं ज्ञानादिधर्मान् विगणन् साम्प्रतं निःश्रेयसे भागवतं पुराणं जातं कुतो योगविदादिसूचकम् साश्चर्यमेतत् कथितं कथानकं ज्ञानादिधर्मान् विगणय्य साम्प्रतं निःश्रेयसे भागवतं पुराणं जातं कुतो योगविदादिसूचकम् सूत उवाच यदा कृष्णो धरां त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्याप्य युद्धवो वाक्यमब्रवीत् उद्धवो एकादशं परिश्रुत्वाप्य उद्धवो वाक्यम् अब्रवीत् उद्धव उवाच त्वं तु यास्यसि गोविन्द भक्तकार्यं विधाय च मच्चित्ते महती चिन्ता तां श्रुत्वा सुखमावह आगतोऽयं कलिर्घोरो भविष्यन्ति पुनः खलाः तत्सङ्गेनैव सन्तोऽपि गमिष्यन्तुग्रतां यदा तदा भारवती भूमिर्गोरूपेयं कमाश्रयेत् अन्यो न दृश्यते त्राता त्वत्तः कमललोचन अतः सत्सुदयां कृत्वा भक्तवत्सलमाव्रज भक्तार्थं सगुणो जातो निराकारोऽपि चिन्मयः त्वद्वियोगेन ते भक्ताः
भक्ताः कथं स्थास्यन्ति भूतले निर्गुणोपासने कष्टमतः किञ्चिद् विचारय इत्युद्धौ वचः श्रुत्वा प्रभाषे चिन्तयद्धरिः भक्तावलम्बनार्थाय किं विधेयं मयेति च स्वकीयं यद् भवेत् तेजस्तच्च भागवते दधात् तिरोधाय प्रविष्टोऽयं श्रीमद्भागवतार्णवम् तेनेयं वाङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरेः सेवनात् श्रवणात् पाठात् दर्शनात् पापनाशिनी सप्ताहश्रवणं तेन सर्वेभ्योऽप्यधिकं कृतं साधनानि तिरस्कृत्य कलौ धर्मोऽयमीरितः दुःखदारिद्र्य दौर्भाग्ये पापप्रक्षालनाय च कामक्रोधजयार्थं हि कलौ धर्मोऽयमीरितः अन्यथा वैष्णवी माया देवैरपि सदुस्त्यजा कथं त्याज्या भवेत् पुंभिः सप्ताहोतः प्रकीर्तितः। सूत उवाच एवं नगाः श्रवणोरुधर्मे प्रकाश्यमाने ऋषिभिः सभायाम् आश्चर्यमेकं सम्भूत तदानीं तदुच्यते संशृणु शौनक त्वं भक्तिः सुतौ तौ तरणौ गृहीत्वा प्रेमैकरूपा सहसा विरासीत् श्रीकृष्ण गोविन्द हरे मुरारी नाथेति नामानि मुहुर्वदन्ति तां चागतां भागवतार्थभूषां सुचारुवेषां ददृशुः सदस्याः कथं प्रवेष्टा कथमागतेयं मध्ये मुनीनामिति तर्कयन्तः ऊचुः कुमारा वचनं तदानीं कथार्थतो निष्पतिताधुनेयम् एवं गिरः सा ससुता निशम्य सनत्कुमारः निजगाद नम्रा। भक्तिरुवाच भवद्भिरद्यैव कृतास्मि पुष्टा कलिप्रणष्टापि कथारसेन क्वाहं तु तिष्ठाम्यधुना ब्रुवन्ति बाह्या इदं ब्रह्मा इदं तां गिरिमुचिरेते भक्तेषु गोविन्द स्वरूपकर्त्री प्रेमैकधर्त्री भवरोगहन्त्री सा त्वं च तिष्ठस्व सुधैर्यसंश्रया निरन्तरं वैष्णवमानसानि ततोऽपि दोषाः कलिजा इमे त्वां द्रष्टुं न शक्ताः प्रभवोऽपि लोके एवं तदाज्ञावसरेऽपि भक्तिः तदा निषण्णा हरिदासचित्ते सकलभुवन मध्ये निर्धनास्तेऽपि धन्या निवसति हृदि येषां श्रीहरेर्भक्तिरेका हरिरपि निजलोकं सर्वथातो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनद्धः ब्रूमोद्यते किम् अधिकं महिमानमेवं ब्रह्मात्मकस्य भुवि भागवताभिधस्य यत् संश्रयान्निगदिते लभते सुभक्ता श्रोतापि कृष्ण समतामलमन्यधर्मैः। इति श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये भक्ति कष्ट निवर्तनम नाम तृतीयो अध्यायः। बोलो वृंदावन बिहारी लाल की जय, व्यास जी महाराज की जय, सुखदेव जी महाराज की जय, अपने गुरु माता पिता की जय। त्वदीयं वस्तु गोविंदम तुभ्यमेव समर्पितम्।